घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत्। इति नीलसरस्वती स्तोत्रं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे
सम्यक् क्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सम्यक् क्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभ्यं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां
प्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडावापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं व्रीव्रीकमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां
शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं व्रीव्रीकमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः
विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धया
पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडा वापि सङ्ग्रामे जडेदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत्। इति नीलसरस्वती स्तोत्रं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्व
गन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणा
शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला
देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं व्रीव्रीकमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयि तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्
विचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनं विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता
तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडेदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रं सम्पूर्णम् घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम् सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं ह्रीं कमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि संग्रामे जडेदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य
स्तोत्रम् सम्पूर्णम्। घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम्। जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम्। सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम्। जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम्। वं ह्रीं ह्रीं कमये देवी बलिहोमप्रिये नमः। उग्रतारे नमो नित्यं त्राहि मां शरणागतम्। बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम्। इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम्। अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा। मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम्। इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते। पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः। इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत्। इति नीलसरस्वती स्तोत्रं सम्पूर्णम्। घोररूपे महारावे सर्वशत्रुभयङ्करी भक्तेभ्यो वरदे देवी त्राहि मां शरणागतम्। सुरासुरार्चिते देवी
सिद्धगन्धर्वसेविते जाड्यपापहरे देवी त्राहि मां शरणागतम् जटाजूटसमायुक्ते लोलजिह्वान्तकारिणी द्रुतबुद्धिकरे देवी त्राहि मां शरणागतम् सौम्यक्रोधधरे रूपे चण्डमुण्ड नमोऽस्तु ते सृष्टिरूपे नमस्तुभं त्राहि मां शरणागतम् जडानां जडतां हन्ति भक्तानां भक्तवत्सला मूढतां हर मे देवी त्राहि मां शरणागतम् वं व्रीव्रीकमये देवी बलिहोमप्रिये नमः उग्रतारे नमो नित्यं त्राहि मां शरणागतम् बुद्धिं देहि यशो देहि कवित्वं देहि देहि मे मूढत्वं च हर देवी त्राहि मां शरणागतम् इन्द्रादिविलसद्वन्ववन्दिते करुणामयी तारे तारति नादस्य त्राहि मां शरणागतम् अष्टभ्यां च चतुर्दशां नवम्यायः पठेन्नरः षण्मासे सिद्धिमाप्नोति नात्र कार्यविचारणा मोक्षार्थी लभते मोक्षं धनार्थी लभते धनम् विद्यार्थी लभते विद्यां तर्कव्याकरणादिकम् इदं स्तोत्रं पठेदस्तु सततं श्रद्धयान्विता तस्य शत्रुक्षयं याति महाप्रज्ञा प्रजायते पीडा वापि सङ्ग्रामे जडिदाने तथा भयः य इदं पठति स्तोत्रं शुभं तस्य न संशयः इति प्रणम्य स्तुत्वा च योनिमुद्रा प्रदर्शयेत् इति नीलसरस्वती स्तोत्रम् सम्पूर्णम्।